देव्युवाच। श्रीकण्ठकरुणासिन्धो दीनबन्धो जगत्पते भूतिभूषित सर्वाङ्ग परात्परतर प्रभो कृताञ्जलिपुटा भूत्वा पृच्छाम्येकं दयानिधे। आद्याया चित्स्वरूपाय निर्विकारा निरञ्जना बोधातीता ज्ञानगम्या कूटस्थानन्दविग्रह अग्राह्यातीन्द्रिया शुद्धा निरीहा स्वावभासिका गुणातीता निष्प्रपञ्चा ह्यवान्मनसगोचरा प्रकृतिजगदुत्पत्तिस्थितिसंहारकारिणी रक्षार्थं जगतो देवकार्यार्थं वासुरद्विषा नासाय धत्ते सा देहं तत्तत्कार्यैकसाधकम् तत्र भूधरनाथाय यज्ञविस्तारहेतवे विद्युत्केशहिरण्याक्षा बालाकादिवधाय च आविर्बभूव या शक्तिर्घोरा भूदाररूपिणी वाराही विकटाकारा दानवासुरनाशिनी सत्यसिद्धिकरे देवी घोराद्घोरतरा शिवा तस्या सहस्रनामाख्यं स्तोत्रं मे समुदीरय। कृपालेशोऽस्ति मयि चेद्भाग्यं मे यदि वा भवेत् अनुग्राह्या यद्यहं स्यां तदा वद दयानिधे। ईश्वर उवाच। साधु साधु वरारोहे धन्या बहुमतासि मे शुश्रूषया समुत्पन्ना भक्तिश्रद्धान्विता तव सहस्रनाम वाराह्या सर्वसिद्धिविधायि च तव चेन्न प्रवक्ष्यामि प्रिये कस्य वदाम्यहम् किन्तु गोप्यं प्रयत्नेन संरक्ष्यं प्राणतोऽपि च विशेषतः कलियुगे न देयं यस्य कस्यचित् सर्वेऽन्यथा सिद्धिभाजो भविष्यन्ति वरानने। ॐ अस्य श्रीवाराही सहस्रनामस्तोत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः श्रीवाराही देवता ऐं बीजं क्रों शक्तिः हुं कीलकं मम सर्वार्थसिद्ध्यर्थे जपे विनियोगः। ॐ वाराही वामनी वामा बगला वासवी वसुः वैदेही वीरशूर्पाला वरदा विष्णुवल्लभा वन्दिता वसुधा वस्या व्यात्यास्या वञ्चिनी बला वसुन्धरा वीतिहोत्रा वीतरागा विहायसी सर्वाखनिप्रिया काम्या कमला काचनी रमा धूम्रा कपालिनी वामा कुरुकुल्ला कलावती याम्याज्ञेयी धरा धन्या धर्मिणी ध्यानिनी ध्रुवा धृतिर्लक्ष्मी जया तुष्टिः शक्तिर्मेधा तपस्विनी वेधा जया कृतिः कान्तिः स्वाहा शान्तिर्दमारतिः लज्जा मतिः स्मृतिर्निद्रा तन्त्रा गौरी शिवा स्वधा चण्डी दुर्गा भया भीमा भाषा भामा भयानक भूदारा भयः भीरुर्भैरवी भङ्गरा भटी घुर्घुरा घोषणा घोरा घोषिणी घोरसंयुता घना घना घर्कराजा घोणयुक्ता घणासिनी पूर्वाग्नेयी या तु याम्या वायुव्युत्तरवारुणी ऐशान्योत्वाधस्थिता च पृष्ठदक्षाग्रवामग हृन्नाभिब्रह्मरन्ध्रार्क स्वर्गपातालभूमिग ऐं श्री ह्रीं क्लीं तीर्थगतिः प्रीतिर्धीर्गिः कलाव्यया ऋग्यजुस्सामरूपा च परापोत्रिण्युदुम्बरा गदासि शक्तिचापेषु शूलचक्रिष्टधारिणी जरते युवती बाला चतुरङ्गबलोत्कटा सत्याक्षरा निधिर्नेत्री धात्री पोत्री परापटुः क्षेत्रज्ञा कम्पिनी ज्येष्ठा दुराधर्षा धुरन्धरा मालिनी मानिनी माता माननीय मनस्विनी। मदोत्कटा मन्युकरी मनुरूपा मनोजवा मेदस्विनी मध्यरता मधुपा मङ्गलामरा माया माता मयहरी मृणानी महिला मृतिः महादेवी मोहहरी मञ्जुर्मृत्युञ्जयामला मांसला मानवा मूला महारात्रिर्मदालसा मृगाङ्कामेन कामान्या महिषग्नि मदन्तिका मोच्छा मोहं मृषा मोघा मदमृत्युमलापः सिंहक्षमहिषव्याघ्र मृगक्रोडाननाधुनी धरिणी धारिणी धेनुर्धरित्री धावनी धवा धर्मध्वना ध्यानपरा धनधान्यधराप्रदा पापदोषरिपुव्याधिनाशिनी सिद्धिदायिनी कलाकाष्ठाक्षमापक्षा हस्त्रुटिश्वासरूपिणी समृद्धा सुभुजा रौद्री राधा रागारमारणिः रामारतिप्रिया रुष्टा रक्षिणी रविमध्यगा रजनी रमणी रेवा रङ्किनी रञ्जिनी रमा रोषा रोषवती रूक्षा करिराज्यप्रदारता रूक्षा रूपवती रास्या रुद्राणी रणपण्डिता गङ्गा च यमुना चैव सरस्वती स्वसूर्मधुः गण्डकी तुङ्गभद्रा च कावेरी कौशिकी पटुः कट्वोरगवती चारा सहस्राक्षा प्रतद्धना सर्वज्ञा शाङ्करी शास्त्री जटाधारिण्ययोरद यावनी सौरभी कुब्जा वक्रतुण्डावधोद्यत चन्द्रापीठा वेदवेद्या शङ्खिनी नीललोहिता ध्यानातीता परिच्छेद्या मृत्युरूपा त्रिवर्गदा अरूपा बहुरूपा च नानारूपा नतानना वृषाकापिर्वृषारूढा वृषेः वृषवाहना वृषप्रिया वृषावत्ता वृषपर्वा वृषाकृतिः कोदण्डिनी नागजूडा चक्षुष्या परमाधिका दुर्वासा दुर्गहा देवी दुरावासा दुरारिहा दुर्गा राधा दुःखहन्त्री दुराराध्या दवीयसी दुरावासा दुष्प्रहस्ता दुष्प्रकम्पा दुरुहिणी सुवेणी रमणी श्यामा मृगव्याधार्कतापिनी उग्राताक्षी पाशुपति कौणपी कुणपासना कपत्तिनी कामकामा कमनीया कलोज्ज्वला कासावहृत्कारकारी कम्बुकण्ठे कृतागमा कर्कशा कारणा कान्ता कल्पा कल्पा कटङ्कटा श्मशाननिलया भिन्ना गजारूढा गजापहा तत्प्रिया तत्परा राया स्वर्भानुकालवञ्चिनी शाखा विशाखा गोशाखा सुशाखा शेषशाखिनी व्यङ्गा शुभाङ्गा वामाङ्गा नीलाङ्गा नङ्गरूपिणी साङ्गोपाङ्गा च सारङ्गा शुभाङ्गा रङ्गरूपिणी भद्रा सुभद्रा भद्राक्षी सिंहिका विनतादितिः हृद्यावत्या सुपत्या च गत्यपत्यप्रिया प्रसूः चर्चिका भोगवत्यम्बा सारसी शबरी नटी योगिनी पुष्कलानन्ता परा साङ्ख्या सची सती निम्नगा निम्ननाभिश्च सहिष्णुच्चाकृती लिपिः दमयन्ती दमी दण्डोद्धण्डिनी दारदायिका दीपिनी दाविनी धात्री दक्षकन्या दम्यादरत् दाहिनी द्रविणी दर्वी दण्डिनी दण्डनायिका दानप्रिया दोषहन्त्री दुःखदारिद्र्यनाशिनी दोषदा दोषकृतोक्त्री दोहती देविका धना दर्वीकरी दुर्वलिता दुर्युगाद्वयवादिनी चराचरानन्तवृष्टिरुन्मत्ता कमलालसा तारिणी तारकान्तारा परमात्माब्जलोचना इन्दुर्हिरण्यकवचा व्यवस्था व्यवसायिका ईशनन्दा नदी नागी यक्षिणी सर्पिणी वरी सुधासुरा विश्वसहा सुवर्णाङ्गदधारिणी जननी प्रीतिभागेशी साम्राज्ञी संविदुत्तमा अमेयारिष्टदमनी पिङ्गळालिङ्गधारिणी चामुण्डा प्लाविनी हाला बृहज्योतिरुरुक्रमा सुप्रतीका च सुग्रीवा हव्यवाहा प्रलापिनी। नभस्या माधवी ज्येष्ठा शिशिरा ज्वालिनी रुचिः। शुक्ला शुक्रा शुचा शोका शुकी भेकी पिकी बकी। पृषदस्वा नभो योनि सुप्रतीका विभावरी। गर्विता गुर्विणी गण्या गुरुर्गुरुधरी गया। गन्धर्वी गणिका गुन्द्रा गारुडी गोपिकाग्रग। गणेशी गामिनी गन्ता गोपतिर्गन्धिनी गवी। गज्जिता गाननी गोणा गोरक्षा गोविदां गतिः। ग्राथिकी ग्रतिकृत्कोष्ठी गर्भरूपा गुणैषिणी। पारस्करी पाञ्चनदा बहुरूपा विरूपिका। ऊहा व्यूहा दुरूहा च सम्मोहा मोहहारिणी। यज्ञविग्रहिणी यज्ञाया यजूका यशस्विनी। अग्निष्टोमात्यग्निष्टोमा वाजपेयश्च षोडशी। पुण्डरीकाश्वमेधश्च राजसूयश्च नाभसः। स्विष्टकृद्बहुसौवर्णो गोसवश्च महाव्रतः। विश्वजिद्ब्रह्मयज्ञश्च प्राजापत्यः शिलायवः। अश्वक्रान्ता रथक्रान्ता विष्णुक्रान्ता विभावसुः। सूर्यक्रान्ता गजक्रान्ता बलिभिन्नागयज्ञकः। सावित्री चाथ सावित्री सर्वतो भद्रवारुणा। आदित्यामय गोदोहा गवामय मृगामय। सर्पमयः कालपिञ्च कौण्डिन्योपनागाहलः। अग्निविद्वादसाहस्वोपांशुः सोमविधोहनः। अश्वप्रतिग्रहो बर्हिरतोऽभ्युदयबुद्धिराट्। सर्वस्वदक्षिणो दीक्षा सोमाख्या समिदाह्वयः। कठायनश्च गोदाः स्वाहाकारस्तनोनपात्। दण्डा पुरुषमेधश्च श्येनो वज्रैशुर्यमः। अङ्गिरा कङ्कभेरुण्डा चान्द्रायणपरायणा। ज्योतिष्टोमः गुदोदशो नन्द्याख्यः पौर्णमासिकः। गजप्रतिग्रहो रात्रिः सौरभः शाङ्कलायनः। सौभाग्यकृच्चकारेशो वैदलायनरामटौ। शोचिष्कारी नाचिकेतः शान्तिकृत्पृष्टिकृत्तथा। वैनतेयोच्चाटनौ च वशीकरणमारणे। त्रैलोक्यमोहनो वीरः कन्दर्पबलशातनः। शङ्खचूडो गजच्छायो रौद्राख्यो विष्णुविक्रमः। भैरवः कवहाख्यश्चावभृतोष्टकपालकः। श्रौषट्वौषट्वषट्कारः पाकसंस्था परिसृति। चयनो नरमेधश्च कारीरी रत्नदानिक। सौत्रामणी च भारुन्दा बार्हस्पत्यो बलङ्गमः। प्रचेता सर्वसत्रश्च गजमेधः करम्भकः। हविस्संस्था सोमसंस्था पाकसंस्था गरुत्मते। सत्यसूर्यश्च मससृक्स्रुवो लोखलमेक्षणे। चपलो मन्थनी मेढे यूपः प्राग्वंशकुञ्चिक। रश्मिरंशुश्च दोभ्यश्च वारुणोदः पविः कुथा। आप्तोर्यामो द्रोणकलशो मैत्रावरुणाश्विनः। पात्नीवतश्च मन्थे च हारियोजन एव च। प्रतिप्रस्थानशुक्रौ च सामिधेनि समित्समा। होताध्वर्युस्ततोग्धाता नेता त्वष्टा च योत्रिक। आग्नेत्रोच्छावकाष्ठावत्ग्रावस्तुत्प्रदत्तकः। सुब्रह्मण्यो ब्रह्मणश्च मैत्रावरुणवारुणौ। प्रस्तोता प्रतिप्रस्थाता यजमानो ध्रुवन्त्रिक। आमिक्षा पृषदाज्यं च हव्यं कव्यं चुरुः पयः। जुहुत्ख्रावोपभृद्ब्रह्मा त्रयी त्रेता तरस्विनी। पुरोडासः पशुकर्ष प्रोक्षणे ब्रह्मयज्ञिनी। अग्निजिह्वा दर्भरोमा ब्रह्मशीर्षा महोदरी। अमृतप्रासिका नारायणी नज्ञादिगम्बरा। ओंकारिणी चतुर्वेदरूपा श्रुतिरणुल्बणा। अष्टादशभुजारम्भा सत्या गगनचारिणी। भीमवक्त्रा महावक्त्रा कीर्तिरा कृष्णपिङ्गळा। कृष्णमूर्धा महामूर्धा घोरमूर्धा भयानना। घोरानना घोरजिह्वा घोररावा महाव्रता। दीप्तास्या दीप्तनेत्रा च चण्डप्रहरणा जटे। सुरभि सौलभि वीची छाया सन्ध्या च मांसला। कृष्णा कृष्णाम्बरा कृष्णशाङ्गिणी कृष्णवल्लभा। त्रासिनी मोहिनी त्वेष्या मृत्युरूपा भयापहा। भीषणा दानवेन्द्रज्ञे कल्पकर्ताक्षयङ्करी। अभया पृथिवी साध्वी केशिनी व्याधिजन्मः। अक्षोभ्याह्लादिनी कन्या पवित्रारोपिणी शुभा। कन्या देवी सुरादेवी भीमा देवी मदन्तिका। शाकम्भरी महाश्वेता धूम्रा धूम्रेश्वरीश्वरी। वीरभद्रा महाभद्रा महादेवी महासुरी। श्मशानवासिनी दीप्ता चितिसंस्था चितिप्रिया। कपालहस्ता खट्वाङ्गी खड्गिनी शूलिनी हली। कान्तारिणी महायोगी योगमार्गायुगग्रह। धूम्रकेतुर्महास्यायुर्युगानां परिवर्तिनी। अङ्गारिण्यङ्कुशकरा घण्टावर्णा च चक्रिणी। वेताळे ब्रह्मवेताळे महावेताळिका तथा। विद्याराज्ञी महाराज्ञी महाराज्ञी महोदरी। भूतं भव्यं भविष्यं च साङ्ख्यं योगस्तपोदमः। अध्यात्मं चाधिदैवं चाधिभूतांश एव च। घण्टारवा विरूपाक्षी शिखिविश्री च यप्रिया। खड्गशूलगदाहस्ता महिषासुरमर्दिनी। मातङ्गी मत्तमातङ्गी कौशिकी ब्रह्मवादिनी। उग्रतेजा सिद्धसेना जृम्भिणी मोहिनी तथा। जया च विजया चैव विनता कत्रुरेव च। धात्री विधात्री विक्रान्ता ध्वस्ता मोच्छा च मोच्छनी। दमनी धर्मिणी दम्या छेदिनी तापिनी तपी। बन्धिनी बाधिनी बन्धा बोधातीता बुधप्रिया। हरिणी हारिणी हन्त्री धरिणी धारिणी धर। विसाधिनी साधिनी च सन्ध्या सङ्गोपनी प्रिया। रेवती कालकर्णी च सिद्धिर्लक्ष्मीररुन्धती। धर्मप्रिया धर्मरतिः धर्मिष्ठा धर्मचारिणी। व्युष्टिख्यातिः सिनीवाली कुहू ऋतुमती मृतिः। त्वाष्ट्री वैरोचनी मैत्री नीरजा कैटभेश्वरी। भ्रमणी भ्रामणी भ्रामा भ्रमरी भ्रामरी भ्रमा। निष्कला कलहानीता कौलाकारा कळेबरा। विद्युज्जिह्वावर्षिणी च हिरण्याक्षनिपातिनी। जितकामा कामृगया कोला कल्पाङ्गिणी कला। प्रधाना तारका तारा हितात्मा हितभेदिनी। दुरक्षरा परब्रह्मा महादाना महाहवा। वारुणी व्यरुणी वाणी वीणा वीणी विहङ्गमा। मोदप्रिया मोदकिनी प्लवनी प्लाविनी प्लुतिः। अजरा लोहिता लाक्षा प्रतप्ता विश्वभोजिनी। मनोबुद्धिरहङ्कार क्षेत्रज्ञा क्षेत्रपालिका। चतुर्वेदा चतुर्भारा चतुरन्ता चरुप्रिया। चर्विणी चोरिणी चारी शाङ्करी चर्मभैरवी। निर्लेपा निष्प्रपञ्चा च प्रशान्ता नित्यविग्रह। स्तव्यास्तव प्रिया व्याळा गुरुराश्रितवत्सला। निष्कळङ्का निरालम्बा निर्द्वन्द्वा निष्परिग्रह। निर्गुणा निर्मला नित्या निरीहा निरघानवा। निरिन्द्रिया निराभासा निर्मोहा नीतिनायिका। निरिन्धना निष्कळा च लीलाकारा निरामया। मुण्डा विरूपा विकृता पिङ्गळाक्षी गुणोत्तरा। पद्मगर्भा महागर्भा विश्वगर्भा विलक्षणा। परमात्मा परेशानी परा पारा परन्तपा। संसारसेतु क्रूराक्षी मोच्छा मुक्ता मनुप्रिया। विस्मयादुच्चया दक्षादनुहन्त्री दयालया। परब्रह्मानन्दरूपा सर्वसिद्धिविधायिनी। एवमुड्डामरातन्त्रान्मयोद्धृत्य प्रकाशितम्। गोपनीयं प्रयत्नेन नाख्येयं यस्य कस्यचित्। यदिच्छसि द्रुतं सिद्धिमैश्वर्यं चिरजीविताम्। आरोग्यं नृपसम्मानं दानान्यस्य तु कीर्तयेत्। नाम्नां सहस्रं वाराह्यां मया ते समुदीरितम्। यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। अश्वमेधसहस्रस्य वाजपेयशतस्य च पुण्डरीकायुतस्यापि फलं पाठात् प्रजायते। पठतः सर्वभावेन सर्वास्युः सिद्धयः करे। जायते महदैश्वर्यं सर्वेषां दयतो भवेत्। घनसारायते वह्निरगाधोक्तिः कणायते। सिद्धयश्च तृणायन्ते विषमप्यमृतायते। हारायन्ते महासर्पा सिंहः क्रीडामृगायते। दासायन्ते महीपाला जगन्मृत्रायतेऽखिलम्। तस्मान्नाम्नां सहस्रेण स्तुता सा जगदम्बिका। प्रयच्छत्यखिलान् कामान् देहान्ते परमां गतिम्। इति उट्टामरतन्त्रे श्री आदिवाराह्यमहात्म्ये।